ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तत् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अच्सन्धिप्रकरणे भवामः। अच्सन्धिप्रकरणस्य त्रयोविंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे अस्माभिः वान्तो यि प्रत्यये इत्यस्य सूत्रस्य अर्थः ज्ञातः। तत्र तदन्तविधेः अपवादविधिः भवति तदादिविधिः। तदादिविधिद्वारा अत्र यकारादौ प्रत्यये परे इति अर्थः प्राप्तः भवति। तत्र वान्तः इति पदद्वारा तत्र ओकारस्य औकारस्य च स्थाने क्रमशः अवादेशः आवादेशश्च भवति इति सः अर्थः अत्र लभ्यते। सोऽपि विषयः अस्माभिः अत्र दृष्टः। ततः यकारादिप्रत्यये परतः उदाहरणद्वयं दृष्टं, गव्यम् अपि च नाव्यम् इति। उदाहरणद्वये अपि तत्र तद्धितसंज्ञकः प्रत्ययः य इति प्रत्ययः भवति। तत्र तद्धितसंज्ञके यकारादौ प्रत्यये परतः गो इत्यस्य स्थाने अवादेशः नौ इत्यस्य च स्थाने आवादेशः भवति इति अस्माभिः तत्र दृष्टम्। तत्र उभयत्रापि प्रत्ययविधानाय पृथक् पृथक् सूत्रद्वयमपि अस्माभिः दृष्टं। गव्यम् इत्यत्र गोपयसोर्यत् अपि च नाव्यम् इत्यत्र नौवयोधर्मविषमूलमूलसीतातुलाभ्यस्तार्य इत्यादि दीर्घं सूत्रं तत्र अस्माभिः स्मृतं। तेन यत् प्रत्ययः कृतः। यच्च सूत्रद्वयम् अस्माभिः इदं तद्धितप्रकरणे पठिष्यते। ततः परं गव्यूतिः इत्यस्य रूपस्य साधनाय तत्र अस्माभिः वार्तिकद्वयं पठितं। गोर्यूतौ छन्दस्युपसङ्ख्यानम् इति एकं वार्तिकं। ततः च अध्वपरिमाणे च इति अन्यत् वार्तिकम्। आभ्यां द्वाभ्यां वार्तिकाभ्यां तत्र गव्यूतिः इति रूपं साधितं। समानमेव उदाहरणं, परन्तु तत्र अर्थभेदः स्थानभेदश्च कारणं भवति वार्तिकद्वयस्य तत्र अत्र आवश्यकतायां। गोर्यूतौ छन्दस्युपसङ्ख्यानम् इत्यनेन तु छन्दसि विषये गम्यमाने एव, नाम वेदस्य विषये गम्यमाने एव तत्र गोशब्दात् यूतिशब्दे परे गोशब्दस्य ओकारस्य स्थाने अवादेशः क्रियते। अत्र च गावः यूयन्ते मिष्यन्ते यस्यां प्रचरभूमौ सा प्रचरभूमिः गव्यूतिः इत्युच्यते इति वेदभाष्ये तत्र भट्टस्वामिना अपि एतादृशः अर्थः कृतः इति सप्रमाणं तत्र वेदे स्वीक्रियमाणः अर्थः अपि अस्माभिः ज्ञातः। ततः च परम् अस्माभिः अध्वपरिमाणे च इति वार्तिकं लोके अपि गोशब्दस्य अवादेशः यूतिशब्दे परतः भवतु इति तदर्थं, नाम लोके प्रयुज्यमानस्य अस्य गव्यूति इति शब्दस्यापि तत्र सिद्धिः अनेन वार्तिकेन जाता। परन्तु लोके तु तत्र अध्वपरिमाणार्थः स्वीक्रियते, नाम मार्गस्य परिमाणार्थे एव तत्र अवादेशः भवति इति। किञ्च यु इति धातोः क्तिन् प्रत्यये सति युति इति प्रयोगः स्यात्। कथं यूतिः इति दीर्घ ऊकारयुक्तः प्रयोगः इति चेत् ऊतियूतिजूति सातिहेति कीर्तयश्च इति पठिष्यमाणे सूत्रे यूतिशब्दः निपातितः, अतः निपातनवशात् तस्य दीर्घ ऊकारत्वम् अथवा दीर्घ ऊकारवत्वम् अस्य यूतिशब्दस्य अस्माभिः साधु एव इत्येव तत्र मन्तव्यम् इति अपि विषयः तत्र अस्माभिः पठितः। ततः परं
विशिष्टः कश्चन पक्षः अत्र अस्माभिः उत्थापितः वर्तते। तस्य पक्षस्य च नितान्तं बुद्धौ स्थापनस्य अपेक्षा अस्ति। पक्षे अस्मिन् काचित् समस्या आदौ नोत्पाद्यते, परन्तु तस्याः समस्यायाः अत्र पूर्वपक्षत्वेन वा अथवा तदेव अवतरणिकात्वेन वा उपस्थापनं क्रियते। अस्य पक्षस्य अथवा अस्याः अवतरणिकायाः उपस्थापनं यत् कृतं वर्तते तस्य सम्यक्तया आदौ ज्ञानं स्यात्। ततः परमेव तस्य नाम समाधानम् अस्माकं सविधे लप्स्यते। अस्याम् अवतरणिकायां जातस्य क्लेशस्य अथवा जातायाः अव्यवस्थायाः। तत्र उक्तं यत् भोः गोयं नौयम् इत्यादिषु तु तत्र यदा अस्माभिः अवादेशः कृतः गव य नाव य अथवा गव यं नाव यं यं नाम तत्र प्रत्ययः तु तत्र य इत्येव वर्तते। अतः तत्र गो अपि च गव अपि च नाव इत्यनयोः पदत्वं न भवति। कुतः न भवति? पदसंज्ञायाः भसंज्ञया बाधः भवति। पदत्वं कथं सम्पद्यते स्म? सा च काचित् प्रक्रिया अस्माभिः दृष्टा। अत्रत्यः च यदि विचारः अवगन्तव्यः तर्हि तस्याः प्रक्रियायाः अवगमनस्य नितान्तम् अपेक्षा अस्ति एव। अतः अहम् अद्य विशेषेण तां प्रक्रियाम् अत्र आवर्तयन्नस्मि। एवं खलु? नाम तद्धितप्रत्ययौ इमौ द्वावपि गोपदेशोर्यत् इत्यनेन विहितः यत् नौवयो धर्म इत्यादिना सूत्रेण विहितः यत्। एवं खलु? उभयोः प्रत्यययोः रूपं समानं, परन्तु अर्थे भेदः भवति। एवं खलु? अस्तु, अर्थे भेदः स्यात् नाम, परन्तु गोः विकारः अथवा नावातार्यम् इत्येवं विग्रहः यदा क्रियते तर्हि तत्र अलौकिकविग्रहः स्थाप्यते। गो ङस् यत्, नौ टा यत् नावा, यतः नावातार्यम् इति विग्रहे तृतीया विभक्तिः अस्ति। एवं खलु? ततः परं तत्र प्रातिपदिकसंज्ञा अपि च नाम कृत्तद्धितसमासाश्चित्तेन प्रातिपदिकसंज्ञा सुब्लुक् नाम गो ङस् य इत्यत्र ङसः लुक् भवति, नौ टा य इत्यत्र टा इत्यस्य लुक् भवति। उभयत्र किम् अवशिष्यते? गो य नौ य। अत्र यः प्रत्ययः लुप्यते सः प्रत्ययलक्षणत्वेन तत्र आश्रीयते। प्रत्ययलक्षणत्वेन तस्य आश्रयः यदि क्रियते तर्हि तत्र गो नौ अनयोः पदत्वं भवति। अनयोः ओकारस्य औकारस्य च स्थाने कृतः यः अवादेशः तत्सहितयोः अपि अनयोः अवादेशो वा एकत्र अवादेशः अपरत्र आवादेशः, तत्सहितयोः अपि अनयोः पदत्वं भवति। अर्थात् गव नाव अनयोः अन्ते पदत्वं भवति। केन? स्वादिष्टु सर्वनामस्थाने नैव सुप्तिङन्तं पदम् इत्यनेन पदत्वं प्राप्तं भवति। पदत्वं भवति इति न वक्तव्यं, पदत्वं प्राप्तं भवति। कुतः? यः प्रत्ययः लुप्तः तस्य लुप्तस्य प्रत्ययस्य आश्रयणेन। तथा चेत् अत्र तदेव लोपशाकल्यस्य हलिसर्वेषाम् इति द्वयोः सूत्रयोः कृते यकारः अथवा वकारः, प्रकृते यकारस्य एव प्रसङ्गः, यकारः पदस्य अन्ते यदि लब्धः भवति तर्हि विकल्पेन लोपः भवति। एवं खलु? यथा हर इह हर इह इति रूपद्वयम् अस्माभिः पूर्वत्र सिद्धमिति तत्र विचारितमासीत् खलु? तदेव हरे इह एचोयवायावः इत्यनेन अयादेशः क्रियते।
एवं खलु हरय इह अस्य यकारस्य विकल्पेन लोपः केन लोपशाकल्यस्य अतः हर इह पक्षे यस्मिन् पक्षे लोपो न भवति तत्र हर्यिह इति भवति। प्रकृते हलि सर्वेषाम् इति तु सर्वेषाम् आचार्याणां मते भवति इति लोपशाकल्यस्य इत्यनेनापि प्राप्यते क्व गवय अपि च नावय इत्यत्र कस्य लोपः प्राप्यते वकारस्य लोपः प्राप्यते। समीचीनम्। कथं पदसंज्ञाम् आश्रित्य परन्तु अत्र पदसंज्ञा एव यदि न स्यात् कृतवकारान्तादेशस्य गव इत्यस्य कृतवकारान्तादेशस्य नाव इत्यस्य च यदि पदसंज्ञा एव न स्यात् तर्हि तत्र पदसंज्ञाम् आश्रित्य प्राप्यमाणः लोपः वलोपः यश्च लोपशाकल्यस्य अपि च हलि सर्वेषाम् इत्याभ्याम् अत्र करिष्यते सः न भविष्यति यदि पदसंज्ञा एव नास्ति। यतः पदान्ते अपेक्षितम् उभयोः कृते अपि वकारः यकारो वा तर्हि तत्र उच्यते भोः यदा यकारादिः प्रत्ययः परतः भवति परन्तु सः यकारादिः प्रत्ययः स्वादिषु भवेत् इत्यपि अस्माभिः अत्रैव अवश्यं ज्ञातव्यं। यतः व्याख्यायाम् अग्रे तादृशाः विचाराः आगमिष्यन्ति येषां तत्र स्पष्टतायै अयं किञ्चित् तत्र विषयः अस्माभिः ज्ञातव्यः। यकारादिः प्रत्ययः परतः अथवा अजादिः प्रत्ययः परतः अजादिः नाम स्वरादिः प्रत्ययः परतः भवति अथवा य इति व्यञ्जनादिप्रत्ययः परतः यदि भवति अर्थात् यकारादिः प्रत्ययः परतः भवति तदा ततः पूर्वं विद्यमानस्य भ संज्ञा भवति यचिभम् इत्यनेन सूत्रेण तदुच्यते अस्माभिः अग्रे पठिष्यते। किञ्चित् अत्र अवगन्तुं यदि प्रयासं कुर्मः तर्हि यचिभम् इति सूत्रं यत्र पठिष्यते तत्र इतोपि विस्तरेण अस्माकं स्पष्टता भविष्यति। समीचीनम्। अतः यकारादिप्रत्ययः अत्र अस्ति एव एषः य परतः अतः भसंज्ञा भवति इदानीं कस्य गव इत्यस्य नाव इत्यस्य च भसंज्ञया पदसंज्ञायाः बाधः क्रियते सा अपवादसंज्ञा अस्ति पदसंज्ञायाः अतः बाधः भवति इति कृत्वा इदानीं पदसंज्ञा एव न स्थिता पदसंज्ञा एव न लभ्यते यदि हलि सर्वेषां लोपशाकल्यस्य इति आभ्यां सूत्राभ्यां तर्हि अत्र वकारलोपोऽपि न सम्भवति अतः गव्यं नाव्यमिति रूपं भवति इति यथा अत्र तथा गव्यूतिः इत्यत्र नास्ति खलु। विचारः तु अत्र अस्ति अस्माकं किमर्थं नास्ति यतः गोयूतिः अवादेशः कृतः केन गौर्यूतौ छन्दस्योपसङ्ख्यानम् इति वेदविषये गम्यमाने अध्वपरिमाणे च इति अध्वनः विषये गम्यमाने अर्थात् मार्गार्थे गम्यमाने इत्यर्थः। परतः कः वर्तते यकारः वर्तते सत्यं परन्तु सः न प्रत्ययस्य आद्यः सः तु यूत् इति शब्दस्य आद्यं व्यञ्जनं वर्तते एवं किल। अतः प्रकृते अन्तर्वर्तिनी विभक्तिः नाम तदेव गोः यूति अथवा गवां यूति गव्यूति इत्यत्र स्वोधातुप्रातिपदिकयोः इत्यनेन कृतः लुक् यस्य प्रत्ययस्य सः प्रत्ययः अत्र आश्रितः भवति नाम लुप्तेपि सति तदाश्रितं कार्यं भवति इति विस्तरेण अग्रे पठिष्यते। सामान्येन प्रत्ययलक्षणविषये उक्तमेव गतेषु पाठेषु अत्रापि उच्यते। एवं तर्हि तत्र परतः यकारादिः प्रत्ययोऽपि नास्ति येन पदसंज्ञायाः नाम लुप्तं प्रत्ययम् आश्रित्य अन्तर्वर्तिनी विभक्तिः नाम या विभक्तिः स्वधातुप्रातिपदिकयोः इत्यनेन लुप्ता जाता वर्तते अन्तः क्वचित् अदर्शनावस्थायाम् अस्ति न दृश्यते परन्तु या न दृश्यमाना वर्तते तामपि आश्रित्य अत्र तदाश्रितं कार्यं भवति। तदाश्रितं कार्यं किं वर्तते पदसंज्ञाख्यं कार्यम्। अतः प्रकृते पदसंज्ञा प्राप्ता भवति गव इत्यस्य समुदायस्य कदा यूत् इति शब्दे परतः तथा चेत् अत्र पदसंज्ञा यदि प्राप्ता तर्हि लोपशाकल्यस्य
तस्य निवारणं कथं तत्तु अग्रे पठनीयं वर्तते इति एतावान् विषयः अस्माभिः गतपाठे चर्चितः। कुतः अत्र विशेषेण स्मृतः इति चेत् अत्र बह्व्यः व्यवस्थाः अस्माभिः, ये श्रोतारः भवन्तस्तत्र प्रथमतया पाठं शृण्वन्तः सन्ति, तैः बह्व्यः व्यवस्थाः एतावता न ज्ञाताः सन्ति। यचिभम् इति सूत्रं विस्तरेण न पठितं वर्तते, प्रत्ययलोपे प्रत्ययलक्षणमिति विस्तरेण न पठितं वर्तते, परन्तु कदाचित् पूर्वं ते व्यवस्थाः श्रुताः स्युः अथवा किञ्चित् सूत्रश्रवणमपि यदि कृतं वर्तते तर्हि अत्र ध्यानेन श्रुतं यदि स्यात् तर्हि निश्चयेन अस्य विचारस्य अत्रैव स्पष्टता कर्तुं शक्यते, क्लेशो नास्ति। किञ्च अयं विषयः गतपाठे अपि श्रुतः, पुनः अधुनापि श्रूयमाणः वर्तते, इतोपि तस्य दार्ढ्यं बुद्धौ भविष्यति इत्यर्थः भवतु। तर्हि एतावान् विषयः व्याख्यात्रा एवम् उक्तः आसीत्। ननु गव्यं नाव्यम् इत्यत्र भत्वेन पदत्वबाधात् लोपशाकल्यसेति हलिसर्वेषाम् इति च वलोपाभावेऽपि गव्यूतिरित्यत्र लोपः स्यात् अन्तर्वर्धिनीं विभक्तिमाश्रित्य पदत्वात् यूतिशब्दस्य यजादिस्वादिप्रत्ययत्वाभावेन तस्मिन् परतः भत्वाभावाच्च इत्यतः आह किमाह यदाह तत्तु समाधानमस्ति, तद् इतः अग्रे अस्माभिः समाधाने प्रवृत्तिः करिष्यते। परन्तु एतावत्पर्यन्तम् अस्माभिः अत्र यः पूर्वपक्षः उपस्थापितः वर्तते, नाम अत्र गव्यूतिः इत्यत्र वकारस्य लोपः स्यात् इति। एवं वा न वा? तर्हि तस्य लोपः कथं प्राप्तः इति विषयः दृढं बुद्धौ तिष्ठेत्। अग्रे समाधानं तु निश्चयेन अस्माभिः प्राप्स्यते, तत्र तु सन्देहः एव नास्ति। परन्तु समाधानं कदा प्राप्यते? यदा समस्या अवगता भवति। समस्या का अस्ति? समस्या एव यदि नावगम्यते तर्हि समाधानेन किं प्रयोजनं? समाधानं न चावगम्यते न च जायते समाधानम्। एवं लोकेपि भवति, शास्त्रे तु भवत्येव। लोके कस्याश्चित् समस्यायाः समाधानं कर्तुं गच्छामः यदि, तर्हि तत्र समस्या आदौ स्पष्टा स्यात्, समस्या का अस्ति इति। ततः परमेव तस्याः समाधानान्वेषणे बुद्धिः प्रवर्तते। अस्तु, प्रकृते समस्या अवगता। गव यूतिः इत्यत्र वकारलोपः प्राप्यमाणः वर्तते, यतः पदसंज्ञायाः कथञ्चित् अत्र बाधः नास्ति। तर्हि कः प्रकारः अत्र आश्रयणीयः येन प्रकृते वकारलोपात् रक्षिताः वयं स्याम इति कथयति। एवञ्च इतः अग्रे अस्माकम् अस्य पाठस्य, अस्य अत्सन्धिप्रकरणस्य 24 पाठः भवत्यारब्धः। किमुच्यते? वान्तः इत्यत्र इत्यादि इति मूले उक्तं। पश्यन्तु, वान्तः इत्यत्र वकारात् गोर्यूतौ इत्यत्र छकाराद्वा पूर्वभागे, अर्थात् वान्तो यि प्रत्यये इति यत् सूत्रं वर्तते, तस्मिन् सूत्रे वकारात् पूर्वम्, एवं खलु? नाम वान्तो यि प्रत्यय इत्यस्य सूत्रस्य यः वकारः अस्ति तस्मात् पूर्वम्। अस्तु, तस्मात् पूर्वं किम् इति तु अग्रे वक्ष्यते। अपि च कथयति गोर्यूतौ इत्यत्र, अर्थात् गोर्यूतौ छन्दस्युपसङ्ख्यानम् इत्यत्र छकाराद्वा पूर्वभागे, नाम गोर्यूतौ छन्दस्युपसङ्ख्यानम् इत्यत्र छकारः वर्तते। यः कः? क्व छन्दसि इत्यत्र यः छकारः वर्तते तस्माद्वा पूर्वभागे लोपो व्योर्वलिति लोपेन वकारः प्रश्लिष्यते इति। तेन श्रूयमाणवकारान्तः आदेशः स्यात्, वकारो न लुप्यते इति यावत् इति आसां पङ्क्तीनाम् अस्माभिः समन्वयनं कर्तव्यं वर्तते। आगच्छन्तु व्याख्यायां। तदेव एतत् पङ्क्तित्रये एव समग्रं समाधानं वर्तते। अतः अवधानेन तत्र सोपानशः अत्र यथा व्याख्याता बोधयन् अस्ति तथा अस्माभिः विषयस्य अवगमनं कुर्वद्भिः अग्रे गन्तव्यं। समीचीनम्। कथयति वान्तो यि प्रत्यये इत्यत्र वकारात् गोर्यूतौ छन्दस्य उपसङ्ख्यानं, नाम गोर्यूतौ इत्येतावदेव उक्तवान्। समग्रं वार्तिकम् अस्माभिः स्वयमेव अवगन्तव्यं।
गोर्यूतौ छन्दस्योपसङ्ख्यानम् इत्यत्र छकाराद्वा पूर्वभागे वकारः प्रश्लिष्यते इत्यन्वयः इति। प्रश्लेषो नाम तत्र वकारः पठ्यते, नाम तत्र वकारः अस्ति इत्यर्थः। वकारप्रश्लेषः तत्र वर्तते। प्रश्लेषो नाम संश्लेषविशेषः, एवं खलु। कस्यचित् तत्र वयं केनचन समुदायेन सह अथवा केनचन तत्र समूहेन सह वयं कस्यचित् स्थापनं यदि कुर्मः, सः प्रश्लेषः अत्र उच्यते इति। सामान्येन अत्र प्रश्लेषशब्दस्य पाठः इति अवगच्छन्तु भवन्तः, अथवा तत्र तस्य उपस्थितिः, तस्य स्थितिः तत्र वर्तते इति प्रश्लेषशब्दस्य अर्थं भवन्तः अवधारयन्तु, एवं खलु। नाम इतोपि सरलतया भाषया कथयामि, नाम वकारः प्रश्लिष्यते नाम तत्र वकारः पठ्यते इति तावदेव। क्व वान्तः इत्यस्मात् पूर्वं गोर्युतौ इत्यादि वार्तिके च छकारात् पूर्वं व इति व्यञ्जनं तत्र प्रश्लिष्यते, तस्य पाठस्तत्र क्रियते। समीचीनम्। अग्रे पृच्छति किं तर्हि व वान्तः इति वच्छन्दसि इति च वकारः कुतो न श्रूयते, एवं खलु। वकारप्रश्लेषः यदि तत्र क्रियते इति भवता उच्यते, नाम वकारस्य पाठः तत्र अथवा वकारस्य तत्र उपस्थितिः वर्तते इति यदि कथयामः, नाम वान्तः इत्यत्र आद्यः यः वकारः वर्तते तस्मादपि पूर्वं कश्चन वकारः वर्तते इति यदि उच्यते, तर्हि व वान्तो यि प्रत्यये इति इत्येवं रीत्या सूत्रस्य श्रवणं कुतो न भवति। अथवा गोर्यूतौ छन्दस्य उपसङ्ख्यानम् इत्यत्र छ इत्यस्मात् पूर्वं व वर्तते, तर्हि गोर्यूतौ वच्छन्दसि उपसङ्ख्यानम् इति कुतो न श्रूयते, तदेव पृच्छन्नस्ति। नाम कुतो न श्रूयते, नाम तर्हि ववान्तः वच्छन्दसि इति च वकारः कुतो न श्रूयते इत्यतः आह। अतः कथयति, नाम तस्य समाधानं यच्छन्नस्ति, नाम तत्र वकारः अस्ति एव परन्तु कुतः न श्रूयते तत्र कारणं कथयन्नस्ति। किं कारणं तत् कथयति। लोपो व्योर्वलि इति लोपेन, मूले पश्यन्तु, लोपो व्योर्वलि इति लोपेन वकारः प्रश्लिष्यते इति। नाम अत्र वकारः अस्ति परन्तु तस्य लोपो व्योर्वलि इत्यनेन लोपः जातः इत्यर्थः। कथयति अन्तर्हितः इति शेषः, नाम लोपो व्योर्वलि इत्यनेन लोपेन सः वकारः प्रश्लिष्टः, नाम अन्तर्हितः, नाम अन्तर्धानावस्थां प्राप्तवान् अस्ति सः वकारः। कस्य कारणेन? लोपो व्योर्वलिः इति सूत्रस्य कारणेन तस्य लोपः एव जातः वर्तते इत्यर्थः। सः तत्र नास्ति इत्यर्थः, एवं खलु। नाम व वान्तो यि प्रत्यय इत्येव स्थितिः आसीत्, परन्तु वलि परतः अस्य प्रशिष्टस्य वकारस्य लोपश्च अदर्शनं तावदेव। सः सर्वात्मना नष्टः इति नास्ति, खलु। प्रसक्तस्य अदर्शनं लोपसंज्ञं स्यात् इति अस्माभिः पठितम्। एवमेव वच्छन्दसि इत्यत्रापि वकारस्य लोपो व्योर्वलि इत्यनेन लोपः जातः, वस्तुतः तत्र सः अस्ति इत्येव अथवा आसीत् इत्येव, एवं खलु। नाम तस्य अन्तर्धानावस्था तत्र जाता वर्तते इति न दृश्यते। तत् सः अन्तर्हितः तत्र वर्तते इति, नाम तस्य अन्तर्धानं जातं वर्तते। तर्हि अग्रे कथयति, ननु प्रश्लेषे सति किमायातं, नाम एतेन प्रश्लेषेण अस्माकं या शङ्का आरब्धा आसीत् तस्याः शङ्कायाः समाधानं कथं भोः, किम् एतेन प्रश्लेषेण। अतः कथयति तेन, मूले पश्यन्तु, तेन श्रूयमाणवकारान्तः आदेशः स्यात् इति कथयति। अग्रे वान्तो इति व्याख्याता, वान्तो इति सूत्रे वकारात् प्राग् व इति प्रश्लिष्यमाणं वान्तस्य विशेषणं। समीचीनं। कस्य विशेषणं? वान्तस्य विशेषणं। विशेषणत्वाच्च तदन्तविधौ सति वकारान्तः इति लभ्यते। समीचीनं। तत्र नाम वकारान्तः एषः व इति,
नाम वकारान्तः एषः वान्तादेशः इत्यर्थः लभ्यते। अवगम्यते? अत्रैव सर्वम् अपि समाधानमस्ति। अतः एतां पङ्क्तिं जागरूकतया अवगच्छन्तु। एवं खलु? वान्तोयि प्रत्यये इति सूत्रे वकारात् प्राग् व इति प्रश्लिष्यमाणं वान्तस्य विशेषणं, तत्र वान्त इति यत् पठितं प्रथमं पदं तस्यैव विशेषणमिदं भवति व इति। विशेषणत्वाच्च तदन्तविधौ सति वकारान्तः इति लभ्यते। नाम वान्तादेशः यः अस्ति सः वकारान्तः भवतु इति अर्थः लभ्यते। एवं खलु? तर्हि भवन्तः अत्र चिन्तयेयुः, भोः यः वान्तादेशः अस्ति सः तु सः आदौ एव वान्तादेशः अस्ति, तस्य पुनः तस्य वान्तादेशः इति कथनस्य अपेक्षा का वा न वा इति चेत् सत्यम्, अपेक्षा नास्ति, परन्तु तथापि कथनं कुतः क्रियते तदग्रे ज्ञास्यते। किं कथयति? तत्र वान्तस्य पुनः वान्तत्ववचनसामर्थ्यात्, नाम अव इति आदेशः वकारान्तः अथवा आव इति आदेशः यः वकारान्तः सः आदौ एव वकारान्तः अस्ति एव खलु, दृश्यते खलु, पुनः सः वकारान्तः सन्नेव प्रवर्तेत इति पुनः तस्य कथनस्य अपेक्षा का इति चेत् अपेक्षा अस्ति। किं कथयति? तत्र वान्तस्य पुनः वान्तत्ववचनसामर्थ्यात् श्रूयमाणवकारवान् वान्तः आदेशः स्यात् इति लभ्यते। एवं खलु? नाम तेन तत्र कः अर्थः? नाम अर्थे दार्ढ्यमायाति इतोपि। नाम एषः वान्तादेशः तथा तादृशः भविष्यति यत् अत्र वकारान्तस्य नाम अत्र अस्य आदेशस्य अन्ते सर्वदा वकारस्य श्रवणं भविष्यत्येव, अत्र विद्यमानस्य वकारस्य लोपो न भविष्यति इति। एवं खलु? क्व वान्तोयि प्रत्यये इत्यस्य क्षेत्रे। एवं खलु? वान्तोयि प्रत्यये इत्यस्य एव क्षेत्रं वर्तते। तदपि किं? गोर्यूतौ छन्दस्य उपसङ्ख्यानम्। एवं खलु? यकारादित्वं तत्र नास्ति, परन्तु वान्तः इति तु गतसूत्रात् अनुवर्तते एव किल। अतः पुनः नाम वकारान्तस्य नाम एषः वकारान्तादेशः वकारान्तः भवति इति वारद्वयं वकारप्रश्लेषद्वारा कथनस्य अपेक्षा एषा एव। नाम अत्र यः वकारान्तादेशः वर्तते सः तस्मिन् वकारान्तादेशे वकारः श्रूयेत अन्ते। एवं खलु? नाम तत्र कथञ्चिदपि लोपशाकल्यस्य अथवा गोर्यूतौ छन्दसु संख्यानं क्षन्तव्यः, लोपशाकल्यस्य अपि च हलिसर्वेषाम् इत्यादीनां गवयूतिः इत्यत्र यदि लोपस्य प्राप्तिः वर्तते तस्याः लोपस्य प्राप्तिः सा लोपस्य प्राप्तिः अत्र न भवेत् इति। एवम् अतिरिक्तप्रश्लेषवचनेन तत्र एषः वकारान्तादेशः एषः वान्तादेशः वकारान्तः एव भवति इति अतिरिक्तवचनेन तयोः प्रकृते बाधः भवति इत्यर्थः। प्रश्लेषसामर्थ्यात् वकारस्य पुनः वकारान्तता विधानेन। एवं खलु? अग्रे कथयति। किं कथयति पश्यन्तु। गोर्यूतौ इत्यत्र च इदमेव वान्तग्रहणम् अनुवर्तते इति तत्रापि श्रूयमाणवकारवान् वान्तादेशः इति लभ्यते इति। नाम वान्तोयि प्रत्यये इत्यत्र वान्तः यः नाम तस्मात् पूर्वं यः वकारः प्रश्लिष्टः, एवं खलु? अतः ततः एव खलु वान्तः अत्र आयाति एतद्वार्तिकं प्रति। क्व? गौर्यूतौ छन्दस्य उपसङ्ख्यानम् इति वार्तिकं प्रति। अतः तद्वार्तिकं गौर्यूतौ इत्यत्र वार्तिके कथयति इदमेव वान्तग्रहणम् अनुवर्तते। नाम गतसूत्रात् वान्तग्रहणस्य अनुवृत्तिः भवति। अनुवर्तते इति तत्रापि श्रूयमाण वकारवान् वान्तादेशः लभ्यते। नाम वार्तिकस्यापि अयमेव अर्थः लभ्यते। कः? नाम वार्तिकेन विधीयमानः यः गो इत्यस्य शब्दस्य ओकारस्य स्थाने वान्तादेशः, सः वान्तादेशः श्रूयमाणवकारवान् स्यात्। नाम तत्र वकारस्य श्रवणं स्यात्, कथञ्चित् लोपशाकल्यस्य इत्यादीनां प्रवृत्त्यापि तस्य लोपः न स्यात्। वकारः तत्र अवश्यम् एव तिष्ठेत्। एतदर्थमेव तत्र प्रश्लेषकल्पना अत्र क्रियमाणा वर्तते। एवं खलु? अग्रे कथयति।
गोर्यूतौ इत्यत्र छकारात् प्राक् व इति प्रश्लिष्यमाणमपि पूर्वसूत्रात् अनुवृत्तस्य वान्त इत्यस्य विशेषणम् इति तदन्तविधिना वान्तत्वलाभे वान्तस्य पुनर्वान्तत्ववचनसामर्थ्यात् श्रूयमाणवकारवान् इति लभ्यते इत्यर्थः। समीचीनं। पुनः पश्यन्तु पङ्क्तिं। गोर्यूतौ छन्दस्य उपसङ्ख्यानम् इत्यत्र छकारात् पूर्वं व इत्यस्य प्रश्लेषः कर्तव्यः इत्युक्तं खलु। तर्हि प्रश्लिष्यमाणमपि पूर्वसूत्रात् अनुवृत्तस्य वान्तः इत्यस्य, नाम पूर्वसूत्रात् वान्तः इति अनुवर्तते खलु, वान्तो इ प्रत्ययस्य वान्तो इ प्रत्यये इत्यस्मात् सूत्रात्, एवं खलु। अतः किं क्व गोर्यूतौ इत्यत्र छकारात् प्राग् व इति प्रश्लिष्यमाणमपि पूर्वसूत्रात् अनुवृत्तस्य वान्त इत्यस्य विशेषणमिति तदन्तविधिना वान्तत्वलाभे, एवं किल, वान्तस्य पुनर्वान्तत्ववचनसामर्थ्यात् श्रूयमाणवकारवान् इति लभ्यते इति। नाम अत्र अन्यत् किमपि नास्ति, तदेव गतसूत्रात् वान्तः इति आगच्छत्येव खलु। अतः तस्य आगमनानन्तरं प्रकृते यः वर्तते अयं वकारः, नाम गोर्यूतौ छन्दस्य उपसङ्ख्यानम् इत्यनेन यः वान्तादेशः क्रियते अव इति अथवा आव इति, सः वान्तादेशः वकारान्तः स्यात्, नाम श्रूयमाणवकारवान् स्यात् इति अत्रापि प्रश्लेषद्वारा एषः अर्थः लभ्यते। क्व गोर्यूतौ छन्दस्य उपसङ्ख्यानम् इत्यत्र। समीचीनं। तेन किं भविष्यति? तेन तदेव, नाम गोयूतिः तद् अवादेशे सति गवयूतिः इत्यत्र वकारस्य लोपः यदि प्राप्यमाणः भवति, कस्मात्, केन, लोपोव्योर्वलि, वकारस्य लोपः नैव, लोपशाकल्यस्य, लोपोव्योर्वलि इत्यनेन तु न प्राप्यते। कुतः? यतः यूति इत्यस्य यकारः वल् प्रत्याहारे नान्तर्भवति, अतः। समीचीनम्। अतः प्रकृते यः वकारः वर्तते, सः यः वान्तादेशः वर्तते, सः श्रूयमाणवकारवान् भवति इत्यर्थः। नाम तत्र वकारः तिष्ठत्येव, तस्य लोपो न भवति इत्यर्थः। तदेव उक्तं पुनर्वान्तवचनसामर्थ्यात् श्रूयमाणवकारवान् इति लभ्यते इति। अग्रे कथयति। किं कथयति? पङ्क्तिं पश्यन्तु व्याख्यायां। नन्वेतावता गव्यूतिः इत्यत्र अवादेशे वकारस्य श्रूयमाणत्वलाभे अपि लोपशङ्का न परिहृता। किं कथयति चेत् नन्वेतावता, नाम एतावता विवरणेन गव्यूतिः इत्यत्र अवादेशे वकारस्य श्रूयमाणत्वलाभे अपि, नाम अवादेशः कृतः, तदनन्तरं तत्र वकारः श्रूयमाणः एव वर्तते खलु, नाम श्रूयमाणत्वस्य लाभे अपि, नाम श्रूयमाणत्वस्य सम्प्राप्तौ अपि लोपशङ्का न परिहृता। नाम अस्य लोपविषयं या आदाय शङ्का आरब्धा आसीत् अस्माभिः, तस्याः परिहारः न जातः। कुतः? अग्रे कथयति वकारो न लुप्यते इति यावद् इति मूले उक्तं खलु। नाम अत्र वकारो न लुप्यते इत्यावद्, नाम लोपशाकल्यस्य इत्यादिभिः सूत्रैः प्राप्यमाणः यः लोपः, तस्य लोपः न भवति इत्यर्थः। एवं खलु। नाम अत्र तदेव लोपशाकल्यस्य इत्यनेन प्राप्यमाणस्य लोपस्य बाधाय एव प्रकृते वकारप्रश्लेषकल्पना क्रियते। या च सूत्रयोः पदयोः प्रश्लेषकल्पना कृता वर्तते, तया प्रश्लेषकल्पनया यानि अत्र उदाहरणानि वर्तन्ते, तेषु उदाहरणेषु, नाम उदाहरणमेकमेव गोयूतिः इत्यत्र अवादेशानन्तरं प्राप्यमाणः यः वकारः वर्तते, तस्य लोपः वारितः भवति इति। कुतः? विशेषविधानसामर्थ्यात्। विशेषविधानं तत्र किं भवति? विशेषविधानं तत्र इदमेव भवति, वकारस्य प्रश्लेषः इत्यर्थः।
वकारस्य श्रूयमाणत्ववचनं वकारः न लुप्यते इत्यर्थे पर्यवसन्नम् इत्यर्थः इति। एवं खलु? नाम वकारः न लुप्यते इति यत् मूले उक्तं, नाम तत्र यः वकारलोपः यः प्राप्यमाणः वर्तते केन? लोपशाकल्यस्य इत्यनेन। तत्र वकारस्य श्रूयमाणत्ववचनं, नाम सः वकारः तत्र अन्ते भवतु, नाम अयं वकारान्तादेशः कीदृशः, अयं वान्तादेशः कीदृशः, अयं वान्तादेशः तादृशः भवतु यस्य अन्ते वकारः एव भवतु इति एतावता कथनेन, नाम अयं वकारः अत्र अवश्यं श्रूयेत एव, तस्य लोपः न स्यात् इति तमेव अभिप्रायम् आदाय कथयन्नस्ति। वकारस्य श्रूयमाणत्ववचनं वकारो न लुप्यते इति अर्थे पर्यवसन्नम् इत्यर्थः। पुनः सः वान्तादेशः आदौ एव वकारान्तः अस्ति, तथापि तत्र वकारस्य प्रश्लेषद्वारा अयं वान्तादेशः वकारवान् स्यात् अथवा वकारान्तवान् स्यात् इति कथने वकारः न लुप्यते इत्येव अर्थः तत्र इत्यस्मिन्नेव अर्थे तत्र तस्य श्रूयमाणत्वं यद् भवति, नाम श्रूयमाणत्ववचनं यत् तत्र क्रियते, नाम वकारप्रश्लेषः तत्र यत् क्रियते तद् वकारप्रश्लेषरूपं वचनं तत्र वकारः न लुप्यते इत्यस्मिन् अर्थे पर्यवसन्नं भवति, नाम एतादृशस्य अर्थस्य तत्र अस्माभिः ज्ञानं प्राप्तं भवति इति। अयं सिद्धान्तः तत्र आविष्कृतः भवति वकारप्रश्लेषद्वारा इति कथयति। अश्रवणस्यैव लोपशब्दार्थत्वात् इति भावः, नाम तत्र लोपस्य अर्थः कः? यः न श्रूयते, अश्रवणस्य एव लोपशब्दार्थत्वादिति भावः। लोपः दर्शनम् इत्यत्र व्याख्यायाम् अयं विषयः स्पष्टः कृतः। एवं श्रवणस्य अभावः यः वर्तते सः श्रवणस्य अभावः एव लोपशब्दस्य वस्तुतः तत्र अर्थः इति। यद्यपि अदर्शनं लोपः इति कथयामः खलु, अदर्शनं नाम तदेव तस्य श्रवणं न भवतु इति, दर्शनं न भवतु इति तु अस्ति एव, परन्तु तस्य तत्र श्रवणं न भवतु इति वस्तुतः अर्थः तस्य। अतः प्रकृते अपि यः वकारः वर्तते तस्य वकारस्य लोपः न भवतु, परन्तु सः वकारः तत्र श्रूयेत अथवा दृश्येत इत्यर्थः। लोपशाकल्यस्य इत्यनेन प्राप्यमाणः तत्र वकारः, तत्र वकारलोपः न भवतु इति, परन्तु तस्य वकारस्य तत्र श्रवणं भवतु एव, वकारः तत्र स्यादेव इति अत्र एतावत् प्रयोजनम्। समाधानं वस्तुतः एतावत् पर्यन्तं सिद्धं भवति, नाम वकारलोपः अत्र प्राप्तः सन्नपि न भवति, नाम लोपशाकल्यस्य इत्यनेन प्राप्तः सन्नपि वकारलोपः न भवति। कुतः? वकारप्रश्लेषसामर्थ्यात्, नाम प्रश्लेषद्वारा किं तत्र स्वीकृतं, प्रश्लेषद्वारा तत्र किम् अस्माभिः साधितं, प्रश्लेषद्वारा इदमेव साधितं यत् अत्र योऽयं व इति वर्णः वर्तते सः तत्र भवतु एव, तस्य लोपः न स्यात् इति। वकारस्य वकारान्तत्वकथनेन तत्र एषा दृढता भवति, नाम तत्र एषः वकारः निश्चयेन श्रूयेत एव, दृश्येत च, अस्य लोपः यथा न स्यात्। इदमेव प्रयोजनं च वकारप्रश्लेषस्य अस्ति। अन्यथा लोपशाकल्यस्य इत्यादिना अत्र वकारस्य लोपस्य निवृत्तिः भवितुं नार्हति। कुतः? यतः अयं वकारः अत्र गोयूतिः गव्यूतिः इत्यत्र यः वकारः सः पदस्य अन्ते एव वर्तते, अन्तर्वर्तिनीं विभक्तिम् आश्रित्य, नाम प्रत्ययलोपे प्रत्ययलक्षणम् आश्रित्य
तस्य पदत्वम् एव अस्ति। अत्र च गव्यं नाव्यम् इत्यादिवत् भसौज्ञायाः प्राप्तिः नास्ति। यतः भसौज्ञायै अग्रे यकारादिः अथवा अजादिः प्रत्ययः अपेक्षितः भवति। प्रकृते अपि तत्र प्रकृते तु यकारादिः प्रत्ययः परतः नास्ति, अपि तु यकारादिः शब्दः एव परतः वर्तते इति। एवं खलु। इतः अग्रे केचन विचाराः अत्र ये उच्यमानाः वर्तन्ते, ते विचाराः उद्ग्रन्थस्थाः वर्तन्ते। एतावत्पर्यन्तं तु तत्र समाधानं वस्तुतः सम्पन्नं वर्तते। समाधानं च किं वक्तव्यं, कथम् अवगन्तव्यम् इति अस्माभिः प्रतिपादितमेव तत्र। अतः अग्रे ये उद्ग्रन्थस्थाः विचाराः पूर्वपक्ष उत्तरपक्षादिकं यद् अस्ति तानपि एकवारं सामान्येन शृणुमः, ततः अग्रे गच्छामः। समाधानं तु एतावता जातं वर्तते ग्रन्थकारदृष्ट्या, ग्रन्थकारमतेन। कथयति इतः पश्यन्तु। यद्यपि वान्तो इति सूत्रे वकारप्रश्लेषस्य तदुदाहरणे गव्यं नाव्यम् इत्यत्र प्रयोजनं नास्ति, एवं खलु। वान्तो इ प्रत्यये तत्र वकारात् पूर्वं प्रश्लेषः भवतु इति खलु उक्तं पूर्वम्। उपरि मूले किमुक्तं, वान्तो इ प्रत्यये वान्तः इत्यत्र वकारात्, गोर्यूतौ इत्यत्र छकाराद्वा इति उक्तवान्। अतः एव वा इति उक्तवान्। तत्र वा अत्र वा इति अर्थः। नाम वान्तो इ प्रत्यये इत्यत्र वा अथवा गोर्यूतौ इत्यत्र वा इति। अतः तद्विषयं स्पष्टीकुर्वन् कथयति। नाम वान्तो इ प्रत्यये इति सूत्रे वकारप्रश्लेषस्य तदुदाहरणे गव्यं नाव्यम् इत्यत्र, नाम वान्तो इ प्रत्यये इति सूत्रस्य यद् उदाहरणद्वयं वर्तते, किं तत् गव्यं नाव्यम् इत्यत्र प्रयोजनं नास्ति। नाम अत्र तु सुतरां प्रयोजनं नास्ति एव। कुतः? तत्र भत्वेन पदत्वस्य बाधेन उक्तलोपस्य अप्राप्तेः, नाम भत्वस्य पदत्वस्य तत्र बाधः एव भवति। अतः उक्तलोपः नाम कः उक्तः लोपः? लोपशाकल्यस्य अथवा हलि सर्वेषां, तस्य तत्र प्राप्तिरेव न भवति। तच्च अस्माभिः पूर्वं ज्ञातमेव, श्रुतमेव, एवं खलु। लव्यम् इत्यादौ स्वतः एव पदत्व अभावा लोपस्य अप्राप्तिः। लव्यम् इति रूपम् अग्रे साधयिष्यते अस्माभिः। तत्र तु लव यम् इत्यवस्थायां नाम लो य इति स्थितिः भवति। सर्वादौ तु मूले लु य इति स्थितिः भवति। तदनन्तरं धातोः गुणः भवति लो य, तदनन्तरम् अवादेशः भवति वान्तो इ प्रत्यये इत्यनेन लव य। वान्तो इ प्रत्यये इत्यस्य एव अग्रे प्रपञ्चं यद् वर्तते धातोस्तन्निमित्तस्य इत्यनेन तत्र भवति अवादेशः, पठिष्यते अग्रे। लव य तत्र तु लोपशाकल्यस्य इत्यस्य प्रवृत्तिः एव न भवति। कुतः? यतः तत्र पदत्वं नास्ति। एषा पङ्क्तिः अवधानेन श्रोतव्या। लव्यम् इत्यादौ स्वतः एव पदत्वाभावात् लोपस्य अप्राप्तिः, नाम अत्र पदत्वमेव नास्ति। लव य इत्यवस्थायां लव इत्यस्य, यथा गव य इत्यत्र गव इत्यस्य पदत्वम् अस्माभिः सम्पादितं, तद्वत् लव य इत्यत्र लव इत्यस्य पदत्वं नास्ति। कुतः? यतः अत्र य इति यः प्रत्ययः विहितः सः प्रत्ययः अस्ति, अङ्गीकुर्मः। यकारादिः अपि अस्ति, अङ्गीकुर्मः। परन्तु लव इत्यस्य पदसंज्ञा तत्र प्राप्तैव न भवति। कुतः? यतः तत्र एकं कारणं तु इदं यत् अत्र पदात् अयं यत् प्रत्ययः न विहितः वर्तते। अत्र तु धातोः अयं यत् इति प्रत्ययः विहितः वर्तते।
गो इत्यत्र तु गो इति पदात् नाम षष्ठ्यन्तात् यत् प्रत्ययः विहितः, ततः परम् अस्माभिः तत्र ङसः लोपः कृतः। नावातार्यम् इत्यत्र नौ इति पदात् यत् प्रत्ययः विहितः। यथा नौ अथवा गो इति पदं वर्तते तत्र तद्धितप्रक्रियायां, तद्वत् अत्र लु तथा नास्ति। लु अत्र धातुः वर्तते लूञ्छेदने। धातोः अत्र यप् प्रत्ययः विहितः वर्तते, स च यप् प्रत्ययः कृत् प्रत्ययः वर्तते इत्यपि समर्थव्यम्। एकः यत् प्रत्ययः तद्धितप्रत्ययः वर्तते, यश्च सर्वदा सुबन्तेभ्यः एव भवति। एवं खलु, तत्र सुपः लुक् अनन्तरं विधीयते, सः विषयः भिन्नः, परन्तु सुबन्तेभ्यः एव तद्धितोत्पत्तिः भवति। कृत्सु अपि एकः यत् पठितः, सः च यत् प्रत्ययः धातोः एव भवति इति। किञ्च तस्य पदत्वमेव नास्ति, नाम लु इत्यस्य तु पदत्वं नास्ति, तस्य तु धातुत्वम् अस्ति। कुतः? ततः धातोः तत्र कथञ्चिदपि तस्याम् अवस्थायां, नाम लव्यम् इत्यत्र लु इति धातोः प्रत्युत्पत्तिः नाम सुपः उत्पत्तिः न भवति। यतः सुप् इति तु प्रातिपदिकात् विहितः, धातोः न विहितः खलु। एवं किल। किञ्च एषः कृतप्रत्ययः वर्तते न वा? कृतः च ये प्रत्ययाः वर्तन्ते ते स्वादौ नान्तर्भवन्ति। स्वादयः प्रत्ययास्तु नाम भसौन्यात् तादृशे एव यकारादौ प्रत्यये परतः वक्तुं शक्यते, यः स्वादिः अपि स्यात्। नाम स्वौज् स्मौट् इत्यतः आरभ्य उरः प्रभृतिभ्यः कप् इत्यतः पूर्वं सः यकारादिः अथवा अजादिः प्रत्ययः पठितः स्यात्। अत्र तु लव्यम् इत्यत्र लूञ्छेदने इति धातोः यत् इति प्रत्ययः उच्यते। सः तु तत्र नाम कृत् प्रत्ययः वर्तते, नाम तस्य कृतसंज्ञा तत्र वर्तते इत्यर्थः। अचो यत् इत्यनेन सह प्रत्ययः विधीयते। अचो यत् इति स्वादिषु नान्तर्भवति तत् सूत्रम्, अतः तेन विहितः एषः प्रत्ययः स्वादिषु न भवति। अतः यकारादिः सन्नपि एषः प्राक्तनस्य भसंज्ञां न प्राप्नोति। किञ्च भसंज्ञायाः अत्र प्रयोजनमपि नास्ति। कुतः? यतः पदसंज्ञा एव न प्राप्नोति। भसंज्ञा तु पदसंज्ञायाः बाधः खलु। भसंज्ञा एव न प्राप्नोति, तर्हि भसंज्ञायाः अपि अत्र चिन्तनं नास्ति। अतः एव तत्र उक्तवान्। अतः एतां पङ्क्तिं पठित्वा साक्षात् भ्रमं न प्राप्नुवन्तु। अत्र विवरणं किञ्चित् ज्ञातव्यं भवति, ततः पङ्क्तिः स्पष्टा भवति। नाम लव्यम् इत्यादौ स्वतः एव पदत्वाभावात् लोपस्य अप्राप्तिः। नाम अत्र पदत्वमेव नास्ति, तर्हि लोपस्य प्राप्तिरपि कुतः स्यात्? यथा लोपशाकल्यस्य हलि सर्वेषाम् इत्यादीनि सूत्राणि पदान्ते विद्यमानं यकारम् अथवा वकारम् अपेक्षन्ते। पदस्य अन्ते यदि नास्ति तर्हि तयोः तत्र प्रवृत्तिः न भवति इति। अस्तु, इत्यपि एषा एका स्पष्टता कृता, येन अग्रिम पठिष्यमाणे सूत्रे अस्माकं भ्रान्तिः यथा न स्यात् तदर्थम्। एवं खलु। अग्रे कथयति, गाम् इच्छति गौयति इत्यत्र क्यजन्ते अपि वकारस्य न लोपप्रसक्तिः इति। गाम् आत्मनः इच्छति, एवं खलु। तत्र क्यजन्ते परतः नाम क्यचि परतः क्यच् प्रत्ययः तेन क्रियते। यथा पुत्रम् आत्मनः इच्छति इति पुत्रीयति इति रूपं खलु निर्मामः, तद्वत् गाम आत्मनः इच्छति इत्यत्र गव्यति इति रूपं सिद्ध्यति। सुबन्तात् धातोः तत्र गोशब्दात् क्यच् प्रत्ययः, गो य तत्र गो इति वान्तोय् प्रत्यय इत्यनेन ओकारस्य वान्तादेशः, गव्य इत्यस्य सनाद्यन्ताधातवः इत्यनेन धातुसंज्ञा भवति। ततः लटितिपिषपि गव्यति इति रूपं सिद्ध्यति, इति क्रियापदं सिद्ध्यति।
एवं खलु। अतः त्यजन्तेऽपि तर्हि अत्र तु गोशब्दात् परतः यकारादिः प्रत्ययः अस्ति एव खलु। यतः क्यचः किम् अवशिष्यते? य अवशिष्यते। समीचीनं। क्यचः य अवशिष्यते, स च स्वादिप्रत्ययः, यतः प्रातिपदिकात् विहितः। स्वादिप्रत्ययः सः इति कृत्वा तत्र गौ इत्यस्य तत्र अन्तर्वर्तिनीं विभक्तिम् आश्रित्य पदत्वं च तत्र आशङ्क्य वकारस्य लोपः स्यात् लोपशाकल्यस्य इत्यनेन अस्माभिः तत्र शङ्क्येत। परन्तु तथा न भवति। कुतः? यतः अत्र पदत्वस्य बाधः अत्रापि भवति इति। परन्तु प्रकृते क्यच् यः विहितः सः क्यच् गो इति शब्दात् खलु विहितः। सः क्यच् स्वादिषु अन्तर्भवति वा न वा इति एकवारं द्रष्टव्यम्। आम्, अयं क्यच् स्वादिषु न अन्तर्भवति। सत्यं सत्यं, स्वादिषु न अन्तर्भवति। यतः स्वादयः तु चतुर्थाध्यायस्य प्रथमाध्यायात् आरभ्यन्ते। अयं क्यच् तु तृतीयाध्याये एव वर्तते। अस्तु, स्वादिषु नान्तर्भवन्ति, अतः यत् पूर्वमुक्तं तत्र परिष्कुर्वन्तु। आम्, तर्हि गो इति शब्दात् क्यचि परतः गो इति शब्दस्य नाम अत्रापि तद् गाम् आत्मनः इच्छति। तत्र गो अम् क्यच् इति वस्तुतः स्थितिः भवति। एवं खलु। ततः तत्र अम् यः वर्तते तस्य लुक् भवति, सः लुकं प्राप्नोति। एवं किल। लुकः परं तदेव लुप्तं प्रत्ययम् आश्रित्य अत्र पदसंज्ञा स्यात्। कस्य? गव य इत्यत्र गव इत्यस्य। परन्तु प्रकृते पदसंज्ञा अस्ति वा न वा इत्यत्र विचारः अस्ति, व्याख्यायां क्रियमाणः वर्तते। वस्तुतः पदसंज्ञा अत्र न भवति। कुतः न भवति इति चेत् तदग्रे उच्यते। नः के इति नियमेन तत्र पदत्व अभावात्। नाम क्यप् प्रत्यये परतः पूर्वं विद्यमानस्य तस्य एव पदसंज्ञा भवति यः नकारान्तः शब्दः भवति। नः के इति। के नाम क्यचि परतः अथवा क्यचि क्यङि परतः नकारान्तस्य एव पदसंज्ञा भवति, नान्यस्य इति। नाम नकारान्तभिन्नस्य पदसंज्ञा न भवति। अत्र तु गव इति अथवा गो इति शब्दः नकारान्ततां न भजते। यथा राजन्, महात्मन् इत्यादयः शब्दाः, तद्वत् नकारान्तता अस्य नास्ति। अतः नह्ये इति नियमात् प्रकृते पदत्वं न भवति। कस्याञ्चिदपि अवस्थायां प्रकृते पदत्वं न भवति। अतः गव्यति इत्यत्रापि पदत्वम् आशङ्क्य वकारलोपः भवति इति न आशङ्कनीयं। कुतः? यतः तत्र पदत्वमेव नास्ति। तदर्थञ्च नह्ये इति सूत्रं किञ्चित् अस्माभिः ज्ञातव्यं भवति। यस्य च विषये सामान्येन तावत् अत्र उक्तं तावदेव। एवं खलु। कथयति अग्रे। तथापि गोर्यूतौ इति वार्तिके, नाम तत्र गोर्यूतौ छन्दस्योपसङ्ख्यानम् इति वार्तिके तदनुवृत्तौ गव्यूतिः इत्यत्र प्रयोजनम् अस्त्येव। नाम गोर्यूतौ इति वार्तिके नाम वान्तः इत्यस्य अनुवृत्तिः भवति खलु। नाम वान्तः इत्यत्र यद्यपि प्रश्लेषः नापि क्रियेत तदापि कार्यं सेत्स्यति इति एतावता अस्माभिः विचारितं। तथापि तत्र प्रश्लेषः यदि तत्र क्रियते, क्व क्रियते? वान्तौ प्रत्यये इत्यत्र यदि प्रश्लेषः क्रियते तर्हि वान्तः इत्यस्य अनुवृत्तिः गोर्यूतौ छन्दस्योपसङ्ख्यानम् इत्यत्र भवति खलु। किञ्च
अध्वपरिमाणे च इत्यत्रापि भवत्येव खलु, एवं खलु। अतः तदेव कथयति। तथापि गोर्यूतौ इति वा किं गोर्यूतौ इति वार्तिके, नाम गोर्यूतौ छन्दस्योपसङ्ख्याने इति वार्तिके तदनुवृत्तौ नाम वान्तः इति अनुवृत्तौ गव्यूतिः इत्यत्र प्रयोजनम् अस्त्येव, नाम गव्यूतिः इत्यत्र प्रयोजनं भवत्येव इत्यर्थः। एवञ्च वार्तिके एव तत्प्रश्लेषः उचितः इति। नाम वार्तिके एव यदि प्रश्लेषः क्रियेत तर्हि तत्रैव तस्य नाम औचित्यम् अस्ति। यतः उभयत्र प्रश्लेषस्य अपेक्षा नास्ति। वस्तुतः उभयत्र तु प्रश्लेषः मूले अपि न उक्तः। पश्यन्तु, मूले पङ्क्तिं ध्यानेन पश्यन्तु। इत्यत्र वान्तः इत्यत्र वकारात् गोर्यूतौ इत्यत्र छकाराद्वा इति उक्तं, नाम तत्र अथवा अत्र इति। यदि तत्र कृतः तर्हि तत्र प्रश्लेषसहितस्य वान्त इत्यस्य अनुवर्तनं भविष्यति। समीचीनम्। अत्रैव यदि प्रश्लेषः कृतः छन्दसि इति तर्हि वान्तः इत्यस्य यदनुवृत्तिः अत्र आगमिष्यति तस्य विशेषणतया अयं प्रश्लेषः उपस्थास्यते। यतः वान्तोयि प्रत्यय इत्यस्य तु क्षेत्रे क्वापि वकारलोपः न प्राप्यमाणः अस्ति इति अस्माभिः दृष्टमेव। गव्यं, नाव्यं, लव्यं, गव्यतिः इत्यादिषु क्वापि न प्राप्यमाणः वर्तते। तर्हि प्रश्लेषस्य अपेक्षा वस्तुतः क्व वर्तते? वार्तिके वर्तते। अतः वान्तोयि प्रत्यये इत्यत्र प्रश्लेषं कृत्वा पुनः प्रश्लेषसहितस्य अनुवर्तनं कुतः? ततः वान्तः इत्यस्य एव अनुवर्तनं भवतु। प्रश्लेषं साक्षात् गोर्यूतौ छन्दस्योपसङ्ख्यानम् इत्यत्रैव कुर्मः। वृथा वकारस्यापि स्वीकारकार्यात् वयं रक्षिताः भवामः। अन्यथा वकारप्रश्लेषसहितस्य वान्त इत्यस्य अनुवर्तनं स्वीकर्तव्यम् इति अनुवर्तनपरकम् एकं पृथक् गौरवं भवति। तन्मा भवतु इति कृत्वा तत्र छन्दस्योपसङ्ख्यानं गोर्यूतौ छन्दस्योपसङ्ख्यानम् इत्यत्रैव प्रश्लेषः उचितः इति कथयन् अस्ति। एवं खलु। अतः कथयति एतस्मादेव अस्वरसात् छकाराद्वा इत्युक्तं। तदेव यत्र अहम् उक्तवान् अधुनैव यत् पङ्क्तिं पुनः अवधानेन पश्यन्तु इति। तत्र छकाराद्वा इत्युक्तं, नाम वा विकल्पेन, नाम तत्र वा अत्र वा। अतः तत्र अस्वारस्यात् अत्रैव प्रश्लेषः भवतु इति पक्षान्तरमपि मूले उक्तम् इत्यर्थः। वस्तुतस्तु वकारप्रश्लेषः अनुपपन्नः इत्युच्यते अग्रे। न उपपन्नः अनुपपन्नः। उपपन्नः नाम सिद्धः, अनुपपन्नः असिद्धः। नाम न सम्भवति, वकारप्रश्लेषकल्पना न भवत्येव, नाम वकारप्रश्लेषः न भवत्येव इति। इतोपि इदानीम् उद्ग्रन्थस्थः विचारः उच्यमानः वर्तते। तर्हि अयं वकारस्य प्रश्लेषः कुतः अनुपपन्नः? तत्र कारणानि उच्यन्ते। नाम कुतः न भवितुम् अर्हति, कुतः अस्याः वकारप्रश्लेषकल्पनायाः सिद्धिः कुतः न भवितुम् अर्हति इत्येतत् तत्र कथयति। तथा सति सूत्रे वार्तिके च प्रश्लिष्टस्य श्रवणप्रसङ्गात् नाम यदि वकारप्रश्लेषः अत्र अस्ति तर्हि तत्र सूत्रे अथवा वार्तिके सः वकारः श्रूयेत खलु, परन्तु न श्रूयते खलु। वा वान्तः वा छन्दसि एवं रीत्या श्रूयेत खलु। तर्हि पुनः तत्र उच्यते भोः उक्तं खलु मूले कारणं वान्तोयि प्रत्यये इत्यनेन तस्य लोपः भवति इति। तदर्थम् अग्रे कथयति, नाम यत् समाधानं दत्तं तस्य अग्रे उत्तरं ददाति। न च अत्र लोपोव्योः इति लोपात् तद् अश्रवणम् इति वाच्यं। नाम लोपोव्योर्वलि इति वकारेण तत्र लोपः जातः वर्तते, अतः वकारः न श्रूयते इति यद् भवता उच्यमानं वर्तते तथा न वक्तव्यं। कुतः न वक्तव्यं तद् अग्रिमे पाठे वक्ष्यते। एतावन्तं सिद्धान्तं बुद्धौ स्थापयामः, अग्रे पुनः चर्चयिष्यामः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। समीचीनम्। अतः विशिष्टः कश्चन एषः विचारः भवति, परन्तु सावधानतया एकैकोऽपि विषयः यदि श्रुतः स्यादारम्भात् निश्चयेन अवगमनपथं
आरूढः सः विचारः भवति इत्यत्र नास्ति संशयः। एवञ्च तत्र चतुर्विंशः पाठः अच्सन्धिप्रकरणस्यास्य अयं सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।